ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्ददामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नः पारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषदो गावो दोग्धा गोपालनन्दन पार्थो वत्सः सुधेर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वघनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकर दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैर्णनदी कैवर्तगः केशव पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं हरिकथा संबोधना बोधितं लोके सज्जनषट्पदैरहरः पेपीयमानं मुदा भूयाद्भारतपङ्कजं कलिमल प्रध्वंसि न श्रेयसे। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसः पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणः। देवाय तस्मै नमः, देवाय तस्मै नमः, देवाय तस्मै नमः। ओम नमो भगवते वासुदेवाय सुरगणः देवाय तस्मै नमः, देवाय तस्मै। इदानीं श्रोतुं शक्यते इति चिन्तयामि। सम्यक् श्रोतुं शक्यते खलु? उत्तमम्, सम्यक् सम्यक्। वयं
इदानीं विश्वरूप दर्शनम् इति अध्यायस्य चिन्तनं कुर्वन्तः स्मः। 9 श्लोकान् वयं तत्र पठितवन्तः। गत सप्ताहे यदा वर्गः न आसीत् तदानीं भवन्तः सर्वे मिलित्वा पूर्वपठितान् श्लोकान् विचारितवन्तः इति चिन्तयामि। यदा यदा वयं तादृशरीत्या समयस्य सदुपयोगं कुर्मः, एतेन सह एव अस्माकं पठनमपि अग्रे गच्छति। अत्र श्लोकेऽस्मिन् बहु सरलतया विषयस्य प्रतिपादनं कृतवन्तः सन्ति। साक्षात् कथं विश्वरूपस्य दर्शने एकस्य सामान्यस्य अनुभवः भवति इति अत्र बोधयति। प्रथमं वयं श्लोकं पठामः, अनन्तरम् अर्थविषये चिन्तयामः। 10 श्लोकः 11 श्लोकः द्वयमपि मिलित्वा वयं पश्यामः। कारणं तस्य अन्वयः मिलित्वा भवति। तेन कारणेन अर्थावगमने सारल्यं भवति। अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम्। पुनः पठामि। अनेकवक्त्रनयनम् अनेकवक्त्रनयनमनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम्। अग्रिमः श्लोकः। दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम्। दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम्। न दृश्यते। न दृश्यते वा? एकनिमेषः। किमर्थं न दृश्यते इति पश्यामि। साक्षात् यूट्यूब् प्रति गच्छति इति चिन्तयामि। इदानीं दृश्यते वा? आम्। आम्। उत्तमम्। पुनः अपि श्लोकं पठामः। वयं दृष्ट्वा सर्वे मिलित्वा श्लोकं पठामः। अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम्। दिव्यमाल्याम्बरधरम्
ദിവ്യഗന്ധാനുലേപനം സർവാശ്ചര്യമയം ദേവം അനന്തം വിശ്വതോമുഖം. सरलः श्लोकः अस्ति. अनेकवक्त्रनयनं पदच्छेदः साक्षात् अनेकवक्त्रनयनम्. अनन्तरम् अनेकाद्भुतदर्शनं पदद्वयमस्ति. अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम्. अनन्तरम् अनेक दिव्याभरणम्. अग्रिम पदम दिव्यानोद्यतायुधम्. दिव्यानेकोद्यतायुधम्. दिव्या अनेकोद्यतायुधम् मिलित्वा पठामः चेत् दिव्यानेकोद्यतायुधम्. चत्वारि पदानि. अनेकवक्त्रनयनं अर्थं त्र वक्त्र वक्त्र मिलित्वा वदामः. अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम्. अग्रिमपदानि दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयम् देवम् अनन्तम् विश्वतोमुखम्. सर्वाश्चर्यमयम् देवम् अनन्तम् विश्वतोमुखम्. सरलतया इदानीं वयं पठितुं शक्नुमः. अनेकवक्त्रनयनमनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयम् देवम् अनन्तं विश्वतोमुखम्. पदार्थः एवं भवति. अनेकवक्त्रनयनम्. अनेकम् इत्युक्ते वयं जानीमः बहूनि यथेष्टं किमस्ति यस्मिन् बहूनि मुखानि बहूनि नेत्राणि च सन्ति. अनेकवक्त्रनयनम्. तस्य विश्वरूपं कथम् अर्जुनः पश्यति इति अत्र वदति. अर्जुनस्य दर्शनसन्दर्भे गत श्लोके वयं दृष्टवन्तः. सामान्य चक्षुषा लौकिक चक्षुषा वयं द्रष्टुं न शक्नुमः. तस्मात् दिव्यनेत्रं दत्तवन्तः भगवान्. दिव्यनेत्रं दत्तवन्तः वा दिव्यदर्शनं दत्तवन्तः वा? दिव्यदर्शनं दत्तवन्तः. यथा सामान्याः अवगच्छन्ति तादृशरीत्या अत्र वदति. कथं सः पश्यति? अनेकवक्त्रनयनम्. बहूनि वक्त्राणि बहूनि मुखानि बहूनि नयनानि. वस्तुतया कस्य बहूनि नयनानि सन्ति? यः पश्यति तस्य एव बहूनि नयनानि. एकैक दर्शनमपि एकैक नयनम् इति अत्र वर्णनं करोति. समग्रं प्रपञ्चं समग्र सृष्टिः यथा वयं पश्यामः सर्वत्र
तत्र यदा भगवन्तम् अनुभवामः तदेव विश्वरूपदर्शनमस्ति। कथं सर्वत्र भगवन्तम् अनुभोक्तुं शक्नुमः? बहुत्वं तत्र वदति, यस्मिन् बहूनि मुखानि बहूनि नेत्राणि विविधतायाम् एकता इति वयं श्रुतवन्तः किल। यदा वयं पृथक् पृथक् इति पश्यामः तदानीं सर्वमपि तस्य व्यक्तित्वं द्योतयति। किन्तु सर्वं मिलित्वा समष्टिरूपेण यदा वयं पश्यामः तदानीम् एक समष्टिरूपम् अपि बोधयति। आहत्य यदा वयं पश्यामः एषः एकः, एषः अन्यः, एतादृशरीत्या पृथक् पृथक् दर्शनं कुर्मः। एकैकनेत्रद्वारा वयं यदा पश्यामः तस्मिन् सन्दर्भे अत्र वदति अनेकानि मुखानि अनन्तरम् अनेक नयनानि, इत्युक्ते विविधरीत्या वैविध्यपूर्ण दर्शनं। तत्र अनेकवक्त्रनयनम्, अनेकाद्भुतदर्शनम्। अनन्तरं कथमस्ति एतद् दर्शनं? विविध आश्चर्योद्भूतं दर्शनं। यदा एकम् एकं वयं पश्यामः तस्मिन् सन्दर्भे अस्माकम् अन्तरङ्गे आश्चर्यम्। अन्यत्र एकत्र एकस्मिन् श्लोके वदति किल, आश्चर्यवत् पश्यति। केचन कथं पश्यन्ति, एनं कथं जनाः पश्यन्ति, आश्चर्यरूपेण पश्यन्ति केचन। इत्युक्ते एकैकसन्दर्भे अपि तेषां दर्शने ते नावीन्यम् अनुभवन्ति, तेषाम् अद्भुतं भवति। तदा अत्रापि भगवान् अस्ति, अन्यत्रापि भगवान् अस्ति, सर्वत्रापि भगवतः चैतन्यं ते अनुभोक्तुं शक्नुवन्ति। किन्तु सामान्याः वयम् इति कारणेन अस्माकं दर्शनसन्दर्भे वयम् अद्भुतेन अथवा आश्चर्येण वयं पश्यामः। आश्चर्यवत् पश्यति कश्चिदेनम् इति वदति किल, समानमेव। अनेक दिव्याभरणम्, कारणं किम्? अनन्तरं पश्यतु, प्रथमं किं वदति? शरीरस्य विषये वदति। अनन्तरं कथं वयं पश्यामः नेत्रविषये वदति। अनन्तरं सामान्यतया कुत्र एतत् सर्वमपि अलङ्कारमस्ति, अनेक दिव्याभरणं, सर्वमपि आभरणानि एव, सर्वमपि भगवतः भूषणानि एव। तस्य शरीरस्य, तस्य गात्रस्य यथा शोभा वर्धमाना भवति तादृशरीत्या तस्य आभरणानि, अनेक दिव्याभरणं। सर्वमपि दिव् इति धातु अस्ति तत्र खलु। सर्वमपि द्योतयति, सर्वं प्रकाशयति, सर्वम् अस्मान् दर्शयति। वयं दिव्याभरण शोभाकारणेन वा अथवा आश्चर्यकारणेन वा सर्वं वयं द्रष्टुं शक्नुमः। यदा कथं दर्शनं भवति स्वाभाविकतया तदेव अत्र वर्णनं करोति। अस्माकं प्रपञ्चे अथवा अस्मान् परितः एतादृश दर्शनं सदा सर्वदा अस्ति। किन्तु तद् द्रष्टव्यं चेत् किम् आवश्यकमस्ति? दिव्यचक्षुषा एव वयं द्रष्टुं शक्नुमः। लौकिकचक्षुषा यदा वयं पश्यामः तदा तत्रत्य दिव्यत्वं
आश्चर्यकरं यदस्ति तद् कदाचित् वयं न अनुभवामः। अस्माकम् अन्तरङ्गं यदा शुद्धं भवति, मनःशुद्धिः यदा भवति, आनन्देन यदा वयं सर्वं द्रष्टुम् आरम्भं कुर्मः, यद् यद् दिव्यमस्ति, यद् यद् प्रकाशं ददाति अथवा ज्ञानस्य प्रसारणं करोति, तत्सर्वमपि अस्माकं कृते आनन्ददायकं भवति। कदा? यदा मनःशुद्धिः भवति तदा, यदा अस्माकं दिव्यचक्षुः भवति तदा। तादृशदर्शनं वयं कर्तुं योग्याः कदा भवति तदा। योग्यता अस्माभिः सम्पादनीया। योग्यतां वयं सम्पादयामः चेत् अणोरणीयान् महतो महीयान्, अणुः अस्ति ततोपि लघु अणुमध्ये अपि, अथवा यद् महत् बृहत् अस्ति तत्र सम्पूर्णमपि वयं तद् दिव्यं चैतन्यम् अनुभोक्तुं शक्नुमः। तद् यः दृष्टा अस्ति तस्य दर्शनं कथं भवति, तस्य नेत्राणि कीदृशानि भवन्ति, तदनुसृतं सः दर्शनं प्राप्नोति इत्यर्थः। सर्वत्रापि दिव्यत्वं कल्पयति, सर्वत्रापि प्रकाश, सर्वमपि प्रकाशपूरितमस्ति इति बोधयति किल। ज्ञानम् इति यदस्ति, प्रकाशः इति यदस्ति, तत् यदा भवति तदानीं सर्वमपि दिव्यम् इति वयम् अनुभवामः। कथं पश्यतु, अनेक दिव्याभरणं, तत्र अलङ्कारार्थं यदस्ति तदपि आभरणानि अपि दिव्यानि भवन्ति। आयुधानि अपि तस्य रक्षणार्थं दिव्यानेकोद्यता आयुध, तत्र आयुधानि अपि तत्र दिव्यानि सन्ति। आयुधं किमर्थं तत्र सूचयति? शक्तेः प्रतीकमस्ति, शक्तिः, तदपि दिव्यमस्ति। दिव्यमाल्याम्बरधरं, दिव्यमाल्याम्बरधरं किमस्ति? दिव्यमाल्याम्बरधरम् इत्युक्ते लोकोत्तरमालावस्त्रधारकम्, अत्युत्तमम् इत्यर्थः। लोकोत्तरम्, अतिश्रेष्ठम् इत्यर्थः। दिव्यमाल्य, मालाः, अनन्तरं किमस्ति? अम्बरम् इत्युक्ते किमस्ति? वस्त्रम्। एतत् सर्वं धृतम् अस्ति, एतत् सर्वं दृश्यमानम् अस्ति। लोकोत्तरम् इत्युक्ते लोके विद्यमान वस्तूनां मध्ये अत्यन्तं श्रेष्ठं सुन्दरं तादृशानि वस्तूनि। दिव्यगन्धानुलेपनं, सर्वत्रापि दिव्यम् इति योजयति, सर्वमपि प्रकाश स्वरूपमस्ति इति बोधयति। कथं वयं वस्तूनाम् अवगमनं कुर्मः? पञ्चभूतानि वस्तूनि यदा भवन्ति तदा नेत्रद्वारा अथवा श्रोत्रद्वारा अथवा नासिकाद्वारा अथवा त्वक् स्पर्शद्वारा अथवा जिह्वाद्वारा एवं एकं कार्यं वयम् अनुभोक्तुं शक्नुमः। अत्र प्रथमं नेत्राणां विषये उक्तं, कथं नेत्रद्वारा दर्शनं भवितुं शक्नोति। तत्पूर्वं श्रवणद्वारा, श्रोत्रद्वारा कथं तद् वयम् अवगन्तुं शक्नुमः इति सूचितम्। अनन्तरं दिव्यगन्धानुलेपनं, तत्र एक सुगन्धस्य प्रसारः भवति, सर्वेषाम् आकर्षणं करोति। तत् भगवतः यद् विश्वरूपम् अस्ति, नेत्राणां द्वारा तस्य पानं कर्तुं शक्नुमः,
श्रोत्राणां द्वारापि तस्य पानं कर्तुं शक्नुमः, नासिकाद्वारापि तस्य अनुभवं वयं प्राप्तुं शक्नुमः। कथं तद्? सर्वविधगन्धेषु अपि एकदिव्यत्वं वयम् अनुभवामः। आकर्षकरूपं तस्य आकर्षणं कुत्र कुत्र भवति? पंच इन्द्रियाणां द्वारा अपि अस्मान् तत् तस्य समीपं नयति, अथवा अस्माकम् अन्तरङ्गे विद्यमान परिवर्तन कारणेन अस्माकं दर्शनस्य परिवर्तन कारणेन वयम् इदानीं दर्शनसन्दर्भे, श्रवणसन्दर्भे, घ्राणसन्दर्भे सर्वत्रापि दिव्यत्वं वयम् अनुभवामः। सर्वत्रापि आकर्षणीयतां वयम् अनुभवामः। तस्य समीपात् विकर्षणं भवति चेत् तत् कार्यम् अस्माभिः अनुभोक्तुं न शक्यते, दूरम् अधिकम् अधिकं भवति। तस्मात् आकर्षणं यदा भवति तदेव भगवतः नाम एवमस्ति किल, भगवान् कृष्णः इत्युक्ते आकर्षयति इति कृष्णः इति एक व्युत्पत्तिः अस्ति। सर्वस्यापि आकर्षणं करोति। भगवतः विश्वरूपदर्शनं यदा भवति, अथवा समग्रं प्रपञ्चम् अस्मान् परितः किं किम् अस्ति तस्य दर्शनं यदा वयं कुर्मः, तस्मिन् सन्दर्भे एकमेकम् अस्मान् तत्र आकर्षयति। आकर्षयति इत्युक्ते अन्तरङ्गं प्रति वयं तत्र गन्तुं शक्नुमः। तादृश अनुभवः यदा भवति तदा सम्पूर्णतया वयम् आनन्देन अनुभोक्तुं शक्नुमः इत्यर्थः। दिव्य माल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखं। दिव्यगन्धेन अनुलिप्तमस्ति इत्यर्थः। दिव्यगन्धानुलेपनं, दिव्यमाल्याम्बरधरं, लोकोत्तरमालावस्त्रधारकं, सर्वमपि आकर्षणमेव, वस्त्रमपि आकर्षणं करोति। इदानीं वयं भगवन्तं यदा द्रष्टुमिच्छामः, प्रार्थयामः, पीताम्बरधारी इति वदामः। किमर्थं? मङ्गलसूचकं वस्त्रमस्ति। पीताम्बरम् इति यदा वदति तादृश दर्शनेन एव अस्माकम् आकर्षणम् अधिकं भवति। सर्वाश्चर्यमयं, सर्वविध आश्चर्ययुक्तम्, एकमेकमपि नेत्रद्वारा भवतु, नेत्राणां द्वारा दर्शनं करोतु, श्रोत्राणां द्वारा श्रवणं करोतु, अथवा घ्राणद्वारा वयं नासिकाद्वारा भगवन्तम् अनुभोक्तुं दिव्यगन्धानुलेपनं तादृश अनुभवः यदा भवतु तदा वयम् अवगन्तुं शक्नुमः वयं भगवतः समीपं विश्वरूपस्य दर्शन समीपे वयं स्मः इति। किल ध्यानं कुर्मः चेत् अस्माकं शुद्धीकरण प्रक्रिया यदा चलति, अस्माकम् अन्तरङ्गं यदा शुद्धं भवति, पूर्वविद्यमानानि वस्तूनि एव, किन्तु तानि वस्तूनि दिव्यानि वस्तूनि इति वयम् अनुभवामः। एकस्य हृदयं निर्मलं भवति चेत् सः एकं पुष्पं कथं पश्यति, द्विविधं तस्य दर्शनं वयं प्राप्तुं शक्नुमः। द्विविधं न, बहु प्रकारेण प्राप्तुं शक्नुमः। एकः स्वार्थी अस्ति इति चिन्तयतु, सः पुष्पस्य दर्शनमात्रे एव सः किं चिन्तयति, तत् पुष्पं मम भवतु इति चिन्तयति। तस्य दर्शन वैचित्र्यकारणेन तस्य सामीप्येन तस्य पुष्पस्य नाशः भवति। अथवा एकः तस्य घटनाविषये पठितुम् इच्छति चेत् पुनः पुनः तस्य पुष्पस्य उपरि शस्त्रक्रियां कुर्वन्
अन्ततो गत्वा किम् अस्ति इति एकम् अन्वेषणं कर्तुं सः शक्नोति अथवा अन्येकः तस्य पुष्पस्य नाशं विना एव तस्य सम्पूर्णं सौन्दर्यं सः आस्वादयितुं शक्नोति तादृशम् आस्वादनं करणीयं चेत् दिव्यत्वं प्राप्तव्यं दिव्यदर्शनं करणीयं तदेव तस्य दर्शनेन किं भवति तस्य सौन्दर्यं वर्धमानमेव भवति प्रतिदिनं प्रतिक्षणं नावीन्यं तत्र वयं द्रष्टुं शक्नुमः सर्वत्र पश्यतु सर्वस्मिन् पदे अपि कथं कथम् अनुभवति सर्वत्र एक दिव्यम् इति योजितवन्तः सन्ति दिव्यं किमपि द्रष्टव्यं चेत् किम् आवश्यकं दिव्यचक्षुषा एव तद् द्रष्टुं शक्नोति दिव्यं किमपि श्रोतव्यं चेत् किम् आवश्यकमस्ति अस्माकं श्रोत्रस्य श्रवणपरिष्कारः भवेत् सर्वमपि अस्माभिः एव अनुभोक्तुं शक्नुमः सर्वमपि वयमेव अनुभवामः सर्वम् अस्मान् परितः एव सन्ति इदानीं विद्यमानानि वस्तूनि एव तदानीमपि भवन्ति अग्रिमश्लोकस्य पठने वयं तद् इतोपि स्पष्टतया अवगन्तुं शक्नुमः कथं विपरीतसन्दर्भे अपि तत् एक दिव्यानुभवम् इति द्रष्टुं शक्नोति इति अग्रिमश्लोके सूचयति अत्र किं वदति प्रत्येकं कार्यमपि द्रष्टव्यं चेत् अस्माकम् उपनेत्रस्य एव परिवर्तनं करणीयं वयं रक्तवर्णस्य उपनेत्रं स्थापयित्वा प्रपञ्चं पश्यामः चेत् सर्वत्र रक्तवर्णमेव वयं द्रष्टुं शक्नुमः किल एकैक वस्तु स्वीकृत्य वयं तस्य परिष्कारं कर्तुं गच्छामः चेत् न भवति तस्मात् दर्शनं कथं करणीयं दिव्यदर्शनं भवेत् नेत्राणि कीदृशानि भवेत् नेत्रमित्युक्ते किम् अस्माकं लौकिकरीत्या वयं पश्यामः तस्य नेत्रस्य विषये न वदति नेत्रस्य नेत्रम् इति उपनिषत् मध्ये एकः प्रयोगः अस्ति श्रोत्रस्य श्रोत्रम् एतस्य पृष्ठतः विद्यमान एकं नेत्रमस्ति तादृशरीत्या वयम् एकमेकं वस्तु स्वीकृत्य पश्यन्तु तत्र सर्वत्रापि वयं दिव्यत्वम् अनुभवामः ऐश्वर्यम् अनुभवामः तदेव वस्तु मयि अपि अस्ति इति वयम् अनुभोक्तुं शक्नुमः एवम् एकाग्रता द्वारा समग्र प्रपञ्चे अपि वयं कथं लयं भूत्वा तिष्ठामः इति वयम् अनुभोक्तुं शक्नुमः तदा एव एतस्य विश्वरूपस्य अनुभूतिः अस्माभिः प्राप्तुं शक्यते विश्वरूप दर्शन पठन संदर्भे विश्वरूपम् अस्माभिः अनुभोक्तव्यं भगवतः दिव्यत्वम् अस्माभिः किञ्चित् किञ्चित् अनुभोक्तव्यं नो चेत् तेन बहु प्रयोजनं न भवति केवलं श्लोकस्य कण्ठपाठः भवति तद् कथं भवति अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यदायुधम् आयुधमपि दिव्यमस्ति इति वदति दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम् समग्र दर्शनं कथं प्राप्तव्यम् इति सूचयति अन्वयः भवति तच्च रूपम् इत्युक्ते भगवतः रूपं कीदृशं भवति अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यदायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम् सामान्य अन्वयक्रमेण एव श्लोकः अपि तत्र लिखितः अस्ति
एवं पठामः चेत् वयं सरलतया अन्वयक्रममपि पठितुं शक्नुमः। प्रतिश्लोकमपि अन्वयं कृत्वा कृत्वा वयं गच्छामः इति कारणेन भगवद्गीतायाः समाप्तिं प्रति यदा वयं प्राप्नुमः तस्मिन् सन्दर्भे संस्कृतस्यापि अध्ययनम् अज्ञात्वा सम्भवति। तस्य तात्पर्यं किमस्ति? सामान्यमेव। भगवान् कृष्णः अर्जुनाय तादृशं स्वरूपं दर्शयामास। भगवान् एव अर्जुनाय तादृशरूपं दर्शितवान्। इत्युक्ते कथं दर्शितवान् इति वदति? भगवान् अस्माकम् अन्तरङ्गं प्रविश्य अस्माकं नेत्रद्वारा कथं द्रष्टव्यम् इति भगवान् बोधयति। तदा बहूनि मुखानि, नेत्राणि, अद्भुतवस्तूनि, दिव्य आभरणानि, लोकोत्तर शस्त्राणि, लोकोत्तर शास्त्राणि च आसन्। तच्च स्वरूपम् अत्यन्तं विस्मयकरं, द्योतमानं, व्याप्तं च आसीत्। पश्यतु, सर्वाणि पदानि शाङ्करभाष्यतः वयं स्वीकृत्य लिखितवन्तः। तच्च स्वरूपं कथं कथमस्ति इति आचार्यैः उक्तम्। अत्यन्तं विस्मयकरमस्ति, तद् आश्चर्यं जनयति। अनन्तरं द्योतमानमस्ति, प्रकाशमानमस्ति, अनन्तरं व्याप्तमस्ति, सर्वत्र अस्ति इत्यर्थः। सर्वत्र व्याप्तमस्ति भगवतः विश्वरूपम् इति अर्थः। अग्रिमं श्लोकं पश्यामः। दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भाः सदृशी सा स्यात् भासस्तस्य महात्मनः। पुनः अपि श्लोकं पठन्तु। श्लोकस्य पठने किञ्चित् काठिन्यमस्ति। दिवि सूर्यसहस्रस्य, दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता, भवेद् युगपदुत्थिता। पश्यतु, दकारं तकारं थकारं त्रयमपि मिलित्वा आगच्छति। भवेत् युगपदुत्थिता, दुत्थिता। चत्वारि रूपाणि, चत्वारि नास्ति, त्रीणि रूपाणि सन्ति तत्र। यदि भाः सदृशी सा स्यात् भासस्तस्य महात्मनः। पदच्छेदः कथं भवति? दिवि सूर्यसहस्रस्य, सूर्यसहस्रस्य भवेद् युगपत् उत्थिता, भवेद् युगपत् उत्थिता। यदि भाः सदृशी सा स्याद् भासः तस्य, स्यात् भासः तस्य महात्मनः। दिवि सूर्यसहस्रस्य भवेद् युगपत् उत्थिता यदि भाः सदृशी सा स्यात् भासः तस्य महात्मनः। पदानामर्थः दिवि इत्युक्ते आकाशे इत्यर्थः। पश्यतु, कथं दर्शनं सूक्ष्मं प्रति नयति भगवान्। सामान्यम् आकाशे वयं सूर्यं द्रष्टुं शक्नुमः, एकदर्शनम्। अन्यत् कथमस्ति? पृथ्वीरूपेण, मैटर् रूपेण अस्ति चेत् वयं द्रष्टुं शक्नुमः। तद् जलरूपेण भवति, किञ्चित् सूक्ष्मदर्शनं भवति। तदेव अग्नि भवति, ततोपि सूक्ष्मत्वं प्राप्नोति। तदेव वायुरूपेण भवति, ततोपि सूक्ष्मत्वं प्राप्नोति। स्पर्शनेनैव तस्य अवगमनं भवति। आकाशरूपेण यदा भवति, वयम् अस्माकम् अवयवानां द्वारा, सामान्य अवयवानां द्वारा आकाशस्य दर्शनं प्राप्तुमेव न शक्नुमः। किन्तु आकाशस्य गुणः कथमस्ति? किमस्ति? शब्दः अस्ति। तस्मात् शब्दद्वारा तस्य
स्वच्छीकरणं शुद्धीकरणम् अवगमनं सर्वं वयं प्राप्तुं शक्नुमः। दिवि इत्युक्ते आकाशे सूर्यसहस्रस्य एकसूर्यः इति न, वयं यदा पश्यामः एकमेव सूर्यं वयं द्रष्टुं शक्नुमः। तस्य एकस्य सूर्यस्य प्रकाशेन समग्रं प्रपञ्चमपि इदानीं सर्वैः द्रष्टुं शक्यते। अहम् अत्र स्थित्वा उपरि पश्यामि, तत्रापि सूर्यं पश्यामि, इतः अन्यं प्रदेशं गत्वा ततः पश्यामि, तत्रापि सूर्यं पश्यामि। सर्वस्थानतः अपि अहं पश्यामि, सः सूर्यः वस्तुतः एकः एव, किन्तु मम अनुभवः कथमस्ति? सहस्र सहस्र सूर्याः सन्ति इति अहम् अनुभवामि। कारणम् एकैकस्थाने पृथक् पृथक् सूर्यम् अहं पश्यामि। तद् सर्वमपि मिलित्वा, सर्वस्य सूर्यस्यापि प्रकाशः मिलित्वा भवति चेत् कथं भवति? दिवि आकाशे सूर्यसहस्रस्य आदित्यसहस्रस्य भवेत् स्यात् किं युगपत् एकस्मिन् सन्दर्भे एकस्मिन् काले उत्थिताः सर्वमपि उद्गताः सर्वेपि सूर्याः मिलित्वा सहस्राधिकं सूर्याः, सहस्रम् इत्युक्ते अनेकम् इत्यर्थे एव अत्र वदति। अनेक सूर्याणां दर्शनं समकाले आकाशे वयम् अनुभवामः चेत्, यदि तादृशं चेत् भाः तस्य कान्तिः तस्य प्रकाशः सदृशी तुल्या सा कान्तिः स्यात् भवेत्। भासः कान्ते तस्य नारायणस्य महात्मना महानुभावस्य। भगवतः कान्तिः भगवतः शोभा कथं भवति इति वदति किल। 10,000 सूर्याः अथवा सहस्राधिक सूर्याः अथवा लक्षशः सूर्याः समानसमये आकाशे, कस्मिन् आकाशे? अस्माकं नभोमण्डले, अस्माकम् अन्तरङ्गे चिदाकाशे सम्पूर्णतया मिलित्वा प्रकाशं वर्षति चेत् कथं भवति? एक अनुभवः भवति किल। एकस्य सूर्यस्य प्रकाशेन एव वयं समग्रं प्रपञ्चमपि द्रष्टुम् अनुभोक्तुं शक्नुमः। किन्तु भगवतः नारायणस्य अनुग्रहः भवति चेत् तस्य कटाक्षेण वयं सहस्रसूर्याः समानकाले आकाशे यदा द्योतयति तादृशं प्रकाशं वयम् अनुभोक्तुं शक्नुमः इति अर्थः। तस्य अन्वयः कथमस्ति? यदि दिवि सूर्यसहस्रस्य भाः युगपत् उत्थिता भवेत्, सा तस्य महात्मनः भासः सदृशी स्यात्। ईश्वर दर्शनं यदा भवति तस्मिन् विषये एव अत्र अस्मान् सूचयति। वयं चिन्तयितुमपि न शक्नुमः, किन्तु यदा वयम् अन्तरङ्गे भगवतः दिव्यत्वं यदा अनुभवामः तदानीं लौकिकचक्षुषा वयं द्रष्टुं शक्नुमः वा? न, अस्माभिः दिव्यचक्षुषा एव तस्य दर्शनं प्राप्तव्यं। तस्मात् अन्तर्दृष्टिः उद्घाटिता भवेत्। तदर्थं किं करणीयम्? एकाग्रता सम्पादनीयं, ध्यानमग्नैः भवितव्यम्। इदानीन्तन विविध दर्शनानि अस्माभिः समापनीयानि, एकत्वम् अस्माभिः प्राप्तव्यम्। तादृश अनुभूतिः यदा भवेत् तदा दर्शनस्य नष्टं भवति वा? न। तस्मिन् सन्दर्भे किं भवति इति वदति? सहस्रसूर्याः मिलित्वा अस्माकम् अन्तरङ्गे प्रकाशं वर्षति। तस्मिन् सन्दर्भे वयम् इदानीं किं किं पश्यामः, कथम् अनुभवामः, ततोपि सूक्ष्मरीत्या ततोपि अनुभवरूपेण वयम् एतत् सर्वम् अनुभोक्तुं शक्नुमः इत्यर्थः। पश्यतु,
आकाशे यदि युगपदेव सहस्रं सूर्याः उत्थिताः स्युः तर्हि तेषां या कान्ति स्यात् सा कान्ति महानुभावस्य तस्य नारायणस्य कान्तेः तुल्या भवेत्। एतस्य श्लोकस्य उल्लेखनं भवन्तः अन्य स्थानेषु अपि द्रष्टुं शक्नुवन्ति। इत्युक्ते यदा प्रपञ्चे विद्यमान शक्तिः कथं भवति इति यदा अणुस्फोटनं यदा अभवत् प्रथमतया अणुबोम्ब् यदा स्फोटनम् अभवत् तस्मिन् सन्दर्भे एकैकस्थाने अपि शक्तेः आविष्कारं दृष्ट्वा ओपन् ह्यूमर् इति अस्ति किल, यः प्रथमं तस्य प्रयोगं कृतवान् सः एतदेव श्लोकम् उक्तवान्। सः गीतां पठितवान् आसीत् वा अहं न जानामि, किन्तु एतद् न जानाति चेत् कथं वदति सः तदेव वदति, सहस्रं सूर्याः आकाशे समानवेलायां प्रकाशिताः भवन्ति चेत् कथं शक्तेः प्रभावस्य अनुभवः अस्माकं भवति, तादृशम् आसीत् तस्य अणुविस्फोटनस्य सन्दर्भे सः अनुभूतवान् इति वदति। पश्यतु, ज्ञानमेव तदपि, किन्तु तस्य उपयोगः कथमस्ति तदनुसृतं तद् दिव्यं भवति अथवा नाशकारित्वं प्राप्नोति। तत्रापि शक्तिः एव, सा शक्तिः विपरीतरूपेण उपयोगं कृतवन्तः इति कारणेन एव तद् सर्वनाशकरम् अभवत्। तस्मादेव भगवान् उक्तवान्, सामान्यचक्षुषा एतस्य दर्शनाय परिश्रमः न करणीयः, दिव्यचक्षुषा प्रथमम् अस्माकं दर्शनं शुद्धं भवेत्, अस्माकम् अन्तरङ्गं स्वच्छं भवेत्। अन्तरङ्गस्य स्वच्छीकरणं विना दिव्यदर्शनं प्राप्नोति चेत् कदाचित् तद् अणुशक्तेः आविष्कारः इव भवितुम् अर्हता अस्ति इत्यपि अस्माभिः अवगन्तव्यम्। पश्यतु, श्लोकः बहु सुन्दरः अस्ति। दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिताः यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः। अन्तरङ्गे तादृश प्रकाशस्य दिव्यानुभवः भवति इत्यर्थः। पश्यतु, यदि दिवि सूर्यसहस्रस्य भाः युगपत् उत्थिताः भवेत् सा तस्य महात्मनः भासः सदृशी स्यात् इति तस्य सामान्यार्थः। दिवि आकाशे सूर्यसहस्रस्य आदित्यसहस्रस्य भवेत् स्यात् युगपत् एकस्मिन् काले उत्थिताः उद्गताः चेत् तादृशं संभवति चेत् भाः कान्तिः तुल्या कान्ति तत् अनुसृतं तादृशमेव कान्तिः भवेत् नारायणस्य महानुभावस्य महात्मनः कान्तेः अनुभवः इत्यर्थः। अनन्तरम् अग्रिममेकं श्लोकमपि पश्यामः। 5 निमेषाः सन्ति। तत्रैकस्तं जगत्कृत्स्नं प्रविभक्तमनेकथा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा। स्वयं स्वस्य अनुभवं कथं भवति इति अर्जुनस्य अनुभवस्य आधारेण तत्र अस्मान् बोधयति। तत्रैकस्थं तत्र एकस्थं तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तम् अनेकथा विविध प्रकारेण इत्यर्थः। प्रविभक्तम् अनेकथा किमभवत्? अपश्यत्
दृष्टवान् अपश्यत् देवदेवस्य शरीरे स्वस्य शरीरे वयं द्रष्टुं न शक्नुमः तस्मात् कुत्र दृष्टवान् सः भगवतः शरीरे देवदेवस्य शरीरे पाण्डवः तदा पाण्डुपुत्रः अर्जुनः तदा दृष्टवान् इत्यर्थः कथं तद् तत्र तस्मिन् एकस्थं वर्तमानम् एकत्र एव सन्ति तस्मिन् सन्दर्भे भूते वा भविष्यति न वर्तमाने प्रेजेंट मध्ये संपूर्णमपि एकस्मिन् स्थाने कालभेदः नास्ति इत्यर्थः तत्र जगत् विश्वं कृत्स्नं सकलमपि संपूर्णं विश्वमपि प्रविभक्तं पृथक् बोधम् अनेकधा बहुधा विविधरूपेण एकस्मिन् स्थाने एकस्मिन् समये सः दृष्टवान् अपश्यत् देवदेवस्य कः देवदेवः अत्र कृष्णः शरीरे तस्य देहे पाण्डवः अर्जुनः तदा तदानीम् एतत् सर्वम् अस्माकं हिन्दू चिन्तनानुसृतं कथमस्ति एक इष्टदेव संकल्पः अस्ति चेत् वयं कथम् एतत् सम्पूर्णं दिव्यं दर्शनं वयं प्राप्तुं शक्नुमः इति प्रतिश्लोके अस्मान् बोधयति अन्वयः कथं भवति तदा पाण्डवः देवदेवस्य तत्र शरीरे अनेकधा प्रविभक्तं कृत्स्नं जगत् एकस्थम् अपश्यत् एकस्मिन् स्थाने सर्वमपि संपूर्णतया सः दृष्टवान् इत्यर्थः तत्रैकस्थं जगत् कृत्स्नं प्रविभक्तमनेकधा अपश्यत् देवदेवस्य शरीरे पाण्डवस्तदा तदा तस्मिन् सन्दर्भे अर्जुनः हरेः तस्मिन् शरीरे हरेः संपूर्ण शरीरे समग्रं प्रपञ्चमपि हरेः शरीरमेव हरेः शरीरे बहुधा विभक्तम् एकैकं पृथक् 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 भिन्नं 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 दृष्टवान् बहुधा विभक्तं सकलमपि जगत् संपूर्णं जगत् एकत्रैव एकस्मिन्नेव स्थाने वर्तमानं तस्मिन्नेव सन्दर्भे कालभेदं विना अपश्यत् सः अनुभूतवान् तो इदानीं युद्धक्षेत्रे अस्ति किल सः कर्मनिरतः अस्ति किल तस्य भविष्यत् किं भवति अथवा भूतं किम् आसीत् इदानीं किम् अस्ति एतत् सर्वमपि भगवान् तस्य कृते अनुभवं दत्तवान् एवमेव तस्य दर्शनस्य वैविध्यमेव अस्माभिः पठनसन्दर्भे अनुभोक्तव्यं तदर्थं वयं तादृशरीत्या किञ्चित् अर्थविशकलनं कुर्मः भवन्तः अपि स्वयम् एकैक पदस्य अपि अन्तरङ्गे कीदृश चिन्तनानि योजितानि सन्ति इति अवगच्छन्तु तादृशरीत्या वयम् अग्रे गच्छामः अद्यतन वर्गस्य परिसमाप्तिः अत्र कुर्मः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति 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 एकवारं भवतां मुखं दर्शयति चेत् परस्पर परिचयः भवति उत्तमम् नमस्ते नमस्ते सर नमस्ते नमस्ते धन्यवाद नमस्ते महोदय धन्यवादः नमस्ते नमस्ते सर्वेषां नमस्कारः नमस्ते महोदय नागराज वदामि नागराज जी नमस्ते न्यूयॉर्क मध्ये
शैत्यं वा औष्ण्यं वा नागराज जी? Not too bad, comfortable. सम्यक् अस्ति उत्तमम्. You should come to New York, stay with me as my guest. आम् आम् गेस्ट् नास्मि, भवतः गृहे अहं तिष्ठामि आगत्य. It will be a pleasure to have you as my esteemed guest. नवम्बर् मासे आगमिष्यामि. नवम्बर् प्रथमदिनाङ्के अहम् आगमिष्यामि. एकमासपर्यन्तम् अमेरिकायां भवामि. Very good. Welcome and looking forward to see you. आम् आम् वर्गः भवति तदा वयं द्रष्टुं शक्नुमः कुत्र अस्ति इति तस्मिन् समये वदामि अपि. Okay. बहु सन्तोषं. मिलामः सर्वेषां. नमस्कारः. अमिता भगिनी नमस्कारम्. चेन्नै नगरे अस्ति वा? आमां महोदय, चेन्नै नगरे गृहे। कथं चलति संस्कृतकार्याणि चेन्नै नगरे? सम्यक् सम्यक् चलति। सर्वे मित्राणि सन्ति किल? अस्माकं रवीन्द्रन् धर्मचन्द्रजी सर्वे सन्ति किल? आमां यदा चेन्नै आगच्छति सूचयतु महोदय, मिलामः। निश्चयेन भगिनि, आगमिष्यामि, चेन्नै आगमिष्यामि. अस्तु महोदय, राम राम। राम राम भगिनी, राम राम. चिन्मय, मिलामः.